अथ नवमोऽध्यायः शूत उवाच इति भीतः प्रजाद्रोहात् सर्वधर्माविवित्सया ततो विनाशनं प्रागाद् यत्र देवव्रतोपतत् तदा ते भ्रातरः सर्वे सदस्वहे शरणभूषितेः अन्वगच्छन् रथे विप्रा व्यासाधोमादयस्तथा भगवानपि विप्रर्षे रथे न सधनञ्जयः स तैव्यरोचतः नृपः कुबेर इव गुज्झकेः दृष्ट्वा निपातितं भूमौ दिवश्च्युत्तमिबाबरं प्रणेमुः पाण्डवाभीष्मं सानुगः सहचक्रिणा तत्र ब्रह्मर्षयः सर्वे देवर्षयश्च सत्तमा राजर्षयश्च तत्रासन् द्रष्टुं भरतपुङ्गवं पर्वतो नारदो धौमौ भगवान् वादरायणः बृहदस्वो भरद्वाजः सशिष्योरनिकासुतः वशिष्ठ इन्द्र प्रमदस्त्रैतो घृत्समदोषितः कक्षिवान् गौतमौ त्रिश्च कौशिकोऽथ सुदर्शनः अन्ये च मुनयो ब्रह्मन् ब्रह्मरातादयो मलः शिष्ये रूपेत आजग्मुः कश्योपाङ्गिरसादयः तान् समेतान् महाभागानुपलभ्यो वसुत्तमः पूजयामास धर्मज्ञो देशकालविभागवित् कृष्णं च तत्प्रभावज्ञः आसीनं जगदीश्वरं विधिस्थं पूजयामास माययोपात्तविग्रहं पाण्डुपुत्राणुपाशीनान् प्रशय प्रेमसङ्गतान् अभ्याचष्टानुरागाश्रै रन्ध्रीभूतेन चक्षुषा अहो कष्टामहोन्यायं यद्यूयं धर्मनन्दनः जीवितुं नार्हत क्लिष्टं विप्रधर्माच्युतशयः संस्थितेऽथि रथे पाण्डो पृथावालप्रजावधूः युष्मत्कृते बहून् क्लेशान् प्राप्ता तोकवती मुहुः सर्वं कालकृतं मन्ये भवतां च यत्प्रियं मपालो यद्वसे लोको वायोरीवो घनावलिः यत्र धर्मसुतो राजा गदा पाणिर्वृकोदरः कृष्णोस्त्री गाण्डिवं चापं सुहृत् कृष्णस्ततो विपत् नाझास्य कर्हि चिद्राजन् ओमान् वेद विधित्सितं यद्विजिज्ञया सया युक्ता मुज्यन्ति कवयोपिः तस्मादिदं दैवतन्त्रं व्यवश्य भरतर्षभ तस्यानुविहितोऽन्याथा नाथा पाहि प्रजः प्रभो एष वै भगवान् साक्षा द्याद्यो नारायणः पुमान् मोहयन्मायया लोकं गूढश्चरति विष्णुषु अस्यानुभावं भगवान् वेदगुह्यतमं शिवः देवर्षि नारदः साक्षात् भगवान् कपिलो नृपः यं मन्यसे मातुलेयं प्रियं मित्रं सुहृत्तमम् अकरोः सचिवं दूतं सौहृद्दादथ सारथिं सर्वात्मनः समदृशो यद्वयश्यानहङ्कृतेः तत्कृतं मतिवैषम्यं निरवद्यस्य न कचित् तथाप्येकान्तभक्तेषु पश्य भूपानुकम्पितं यन् सुंस्तेजतः साक्षात् कृष्णो दर्शनमागतः भक्त्यावेश्य मनो यस्मिन् वाचा यन्नाम कीर्तयन् त्यजन् कलेवरं योगी मुच्यते कामकर्मभिः स देवदेवो भगवान् प्रतीक्षतां कलेवरं यावदिदं हिनोम्यहम् प्रसन्न्यहासारुणलोचनोल्लश मुखाम्बुजो धानपतश्चतुर्भुजः सूत उवाच युधिष्ठिरस्तदा कर्ण्यं शयानां सरपञ्जरे अपृच्छद् विविधान् धर्मा ऋषीणां चानुसृण्वतां पुरुषस्वभावाभिहित्यान् यथा वर्णं यथाश्रमं वैराग्यरागोपाधिभ्या माम्नातुर्भयलक्षणान् दानधर्मान् राजधर्मान् मोक्षधर्मान् विभागसः स्त्रीधर्मान् भगवद्धर्मान् समासव्य सयोगतः धर्मार्थकाममोक्षांश्च सहोपायान् यथा मुने नान्याख्यानेतिहासेषु वर्णयामास तत्त्ववित् धर्मं प्रवतदस्तस्य सकालः प्रत्युपस्थितः
यो योगिनश्चन्दमृतो वाञ्छितस्तत्तुरायणः तदोपसंहृत्य गिरः सहस्रणीर्विमुक्तसङ्गं मन आदिपुरुषे कृष्णे लसत्पीठपते चतुर्भुजे पुरः स्थितिर्मीलितदृग्वधारयत् विशुद्धया धारणया हता शुभस्तदीक्षयैवाशुगतायुभव्यतः निवृत्तसवीन्द्रियवृत्तिविभ्रमः तुष्टावजन्यं विसृजन्मदार्दनम्। श्रीभीष्म उवाच इति मतिरुपकल्पिता वितृष्णा भगवति सात्वतपुङ्गवे विभुम्नि स्वसुखमुपगते कचिद्विहर्तुं प्रकृतिमुपेयुषि यद्भवप्रवाह त्रिभुवनकमनं तमालवर्णं रविकरगौरवराम्बरं दधाने वपुरलकपुलावृताननाब्जं विजयसखेरतिरस्तु मेन्यवद्या युधितुरगरजो विधुम्रविश्वक् कचलुलितश्रमवार्यलङ्कृताश्ये मम निशितसरेवीर्विद्यमान त्वचि विलसत्कवचेस्तु कृष्ण आत्मा सपदि सखिवचो निशम्य मध्ये निजपरयोर्वलयोरथं निवेश्य स्थितवति परसैनिकायुरक्ष्मा ऋतवति पार्थ सखेरतिर्ममास्तु व्यवहितपुतनामुखं निरीक्ष्य स्वजनवधाद् विमुखस्य दोषबुद्ध्या कुमतिमहरदात्मविद्यया चरणरतिः परमस्य तस्य मेस्तु स्वनिगममपहाय मत्प्रतिज्ञा मृतमधिकर्तुमबुप्लुतो रथस्त धृतरथचरणोऽभ्ययाच्च लघु हरिरिवहन्तुमिभं गतोत्तरीयः सितविशिखहतो विशीर्णदंसः क्षतजपरिप्लुत आततायिनो मे प्रसभमभिससारमद्वधार्थं स भवतु मे भगवान् गतिर्मुकुन्दः विजयरथ कुटुम्ब आततोत्रे धृतहयरश्मिनि तच्छिये क्षणीये भगवतिरतिरस्तु मे मुमूर्षो यमिह निरीक्षहतागता सरूपम् ललितगतिर्विलासवल्गुहाश प्रणयनिरीक्षणकल्पितोरुमानः कृतमनुकृतवत्य उन्मदान्धः प्रकृतिमगन् किल यस्य गोपबध्वा मुनिगणनिपवर्यसङ्कुलेस्तु सदसि युधिष्ठिरराजसूय येषाम् अर्हणमुपपेद ईक्षणीयो मम दृशि गोचर एव आविरात्मा तमिममहमजं शरीरभाजां हृदि हृदिधिष्टतमात्मकल्पितानां प्रतिदृशमिव नैकधार्कमेकं समधिगतोऽस्मि विधूतभेदमोह। सूत उवाच कृष्ण एवं भगवति मनोवाग्दृष्टिवृत्तिभिः आत्मनात्मा न भावेश्य श्रोयन्त्याश्वास उपारमत् सम्पद्यमानमाज्ञाय भीष्मं ब्रह्मणि निष्फले सर्वे बभूवुस्ते तूष्णीं वयांसीव दिनातये तत्र दुन्धुभयो नेदुर्देवमानववादितः ससंशुः साधवो राज्ञां ख्यात्पेतुः पुष्पविष्टयः तस्य निर्हरणादीनि सम्परेतस्य भार्गव युधिष्ठिरः कारयित्वा मुहूर्तं दुःखितोऽभवत् तुष्टुबूर्मणयोरिष्टा कृष्णं तद्गुह्यनामभिः ततस्ते कृष्णहृदयः साश्रामान् प्रयुयु पुनः ततो युधिष्ठिरो गत्वा सः कृष्णो गजाभयं
पितरं शान्तयामास गांधारीं च तपस्विनीं पित्रा चानुमतो राजा वासुदेवानुमोदितः चकार राज्यं धर्मेण पितृपैतामहं विभुः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे युधिष्ठिरराज्यप्रलम्भो नाम नवमोऽध्यायः।